नमस्ते रामः राजमणिः सदा विजयते रामं रमेशं भजे रामः राजमणिः सदा विजयते रामं रमेशं भजे रामेण अभिहतः निशाचरचमो रामाय तस्मै नमः रामेण अभिहतः निशाचरचमो रामाय तस्मै नमः रामात् नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामात् नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर धन्यवादः। रामः राजमणिः सदा विजयते रामं रमेशं भजे रामेण अभिहत निशाचरचमो रामाय तस्मै नमः रामात् नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामः राजमणिः सदा विजयते रामं रमेशं भजे रामेण अभिहतः निशाचरचमो रामाय तस्मै नमः रामात् नास्ति परायणं परतरं रामस्य दासः अस्म्यहं दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। समर्पण संभाषण संस्कृतं वार्तावाहिनी फोन पे नंबर 9844 96 41 892।